सर्वेभ्यो नमः। नमस्कारः। नमस्कारः। गतपर्याये क्रियापदपरिचयं वयम् आरब्धवन्तः। तस्यामेव शृङ्खलायाम् अनुवर्तनं भवति। का नाम क्रिया, क्रियापदं किं भवति इति ईषत् स्वरूपं गतकक्षायाम् अस्माभिः किञ्चित् आरब्धम्। यथा क्रियते अनया इति क्रिया, क्रिया इति शब्दः कथं निष्पद्यते, क्रियायाः स्वरूपं किम् इति वाक्यपदीय प्रमाणम् आश्रित्य क्रियायाः लक्षणं वयं किञ्चित् अधीतवन्तः। क्रियातः क्रियापदं, क्रिया इत्युक्ते एक्शन भवति, धातुः रूट् भवति, क्रियावाचकः भवति, धातोः प्रत्ययाः भवन्ति, तेन क्रियापदं सिद्ध्यति। उदाहरणार्थं भूसत्तायाम् इति भू इति क्रिया, भू इति क्रियातः नाम क्रियावाचक धातुतः भवति इति क्रियापदं सिद्ध्यति। तत्र व्याकरण प्रक्रिया यदा क्रियते तदा भवति इति रूपं सिद्ध्यति। तत्र भवति इत्यत्र किं किम् अस्ति? भवति, पठति, लिखति, हसति इत्यादिषु क्रियापदेषु सर्वत्रापि भू इति क्रिया नाम क्रियावाचकः धातुः शब्दः, ति इति प्रत्ययः। भू इति धातोः व्यापारः पुनः फलम् इति अर्थद्वयं भवति। ति इति तिङ् प्रत्ययः, ति इति प्रत्ययस्यापि कर्ता, कर्म, संख्या, कालाः अर्थाः भवन्ति। व्यवहारेण वयं ज्ञातुं शक्नुमः। भवति, पठति इत्युक्ते पठनक्रियां करोति इत्यर्थः। तर्हि तत्र पठनम् इति क्रियागता फलमपि आगतं, ति इत्यनेन एकवचनम् आगतं, कर्ता लब्धः, एवं कालः, पठति इत्युक्ते वर्तमानकालः इति एवं रूपेण पठति इति क्रियापदं यत्किञ्चित् पश्यामश्चेत् एते अर्थाः अस्माभिः अवलोक्यन्ते। पठति इत्युक्ते यः कश्चित् कर्तृकः एकत्वसंख्या विशिष्टः वर्तमानकालिकः पठनानुकूलव्यापारः इति एतादृशः कश्चन बोधः तत्र वैयाकरणमतानुसारं भवति। नैयायिकानां मतं भिन्नं भवति, मीमांसकानां मतं भिन्नं भवति, भवतु तेषां मतं तत्, परन्तु व्याकरणशास्त्रदृष्ट्या एकं क्रियापदं भवति चेत् तत्र एतादृशः शाब्दबोधः भवति। शब्दात् आगतः बोधः, शाब्दबोधः। पठति इत्युक्ते इदानीं यथा उक्तं, यः कश्चित् कर्तृकः एकत्वसंख्या विशिष्टः वर्तमानकालिकः पठनानुकूलव्यापारः इति एवं रूपेण पठति इति क्रियापदस्य आहत्य अर्थः बोध्यते। स एव शाब्दबोधः। पठति इति शब्दं श्रुत्वा किं किं बुध्यते, किं किम् अस्माभिः ज्ञायते इत्युक्ते तत्र क्रिया, फलं, संख्या, कर्ता अथवा कर्म यत्किमपि अस्ति तत्, कालः इति एते अर्थाः अस्माभिः एकस्य क्रियापदस्य श्रवणेन ज्ञायन्ते। तत्र क्रियापदसन्दर्भे 10 लकाराः सन्ति। पुनः प्रत्येकं लकारेपि 9 वचनानि सन्ति, 3 पुरुषाः सन्ति इति क्रमेण तस्मिन् विषये वयं पठामः। यथा विभक्ति विषये नामपद
पठनसन्दर्भे अस्माभिः सुप् इति प्रत्ययः पठितः, सु औज सम्मौट् इति। एवमेव क्रियापदसन्दर्भे तिङ् इति प्रत्ययाः भवन्ति। तिङ् इति सुप् तिङ् तिङ् इति ये प्रत्ययाः सन्ति ते एतेषां स्थाने भवन्ति। दशानां लकाराणां स्थाने तिप् तस् झि इत्यादि प्रत्ययाः अग्रे वक्ष्यमाणाः भवन्ति। अतः तस्मात् पूर्वं दश लकारान् वयं ज्ञास्यामः। के ते दश लकाराः इति चेत् लट् लिट् लुट् लृट् लेट् लोट् लङ् लिङ् लुङ् लृङ् इति आहत्य दश लकाराः सन्ति। अत्र पश्यन्तु, सर्वत्रापि इत्युक्ते पञ्चसु षट्सु लकारेषु टकारः वर्तते, टित् अस्ति, टकारः इत् वर्तते। अतः टित् लकाराः षड् भवन्ति। ङित् ङकारः इत्यस्ति लङ् लिङ् लुङ् लृङ्, अतः ङित् लकाराः चत्वारः सन्ति। आहत्य दश लकाराः। क्रमेण एतेषाम् अवगमनं कथम् इत्युक्ते माहेश्वरसूत्रे अ इ उन् इति एवं रूपेण वर्तते। वर्णाः क्रमेण उच्चारिताः। तद्वदत्रापि लट् इत्यत्र अ वर्तते, लिट् इत्यत्र इ, अ इ, लुट् नाम उ, पुनः ऋ लृक् अ इ उ, ऋ इति लृ इति ऋ इति, लृ इति नास्ति, पुनः ए ओ ए ओङ् इति माहेश्वरसूत्रम्। अतः कथम् अस्माभिः एते लकाराः स्मर्तव्याः इति चेत् माहेश्वरसूत्राणि यदि स्मरामः तर्हि क्रमेण लट् लिट् लुट् लृट् लेट् लोट् एवं रूपेण क्रमेण वयं दश लकारान् अपि स्मर्तुं शक्नुमः। एवमेव लङ् लिङ् लुङ् लृङ्, अत्रापि अ इ उ ऋ। अत्र व्याख्यानात् लृ इति स्वरवर्णः नास्ति, तत्र ऋ इत्येव स्वरवर्णः। यतोहि माहेश्वरसूत्रे ऋ लृक् इति ऋकारः अपि अस्ति, लृकारः अपि अस्ति, परन्तु अत्र ऋ इत्येव स्वीकरणीयं। यतोहि तत्र लस्य इति एकम् अधिकारसूत्रं वर्तते। अतः लकारस्य स्थाने अग्रे तिबादयः आदेशाः भवन्ति। अतः लृ इति अत्र स्वरवर्णः नास्ति, अपितु लकारः व्यञ्जनमेव, ऋ इति स्वरवर्णः। अतः अ इ उ ऋ, लृ इति नास्ति, पुनः ए ओ। एवं रूपेण माहेश्वरसूत्राणाम् आधारेण लकारान् स्मर्तुं शक्नुमः। अत्र पञ्चमः यः लकारः अस्ति लेट् इति, लेट् वेदे, लेट् लकारः वेदे एव भवति, न तु लौकिकसंस्कृते लौकिकव्यवहारे। अतः पञ्चमः लकारः छन्दोमात्रगोचरः इति लिखितं कौमुद्यां। नाम पञ्चमः लेट् लकारः केवलं वेदेषु एव गोचरीभवति, वेदेषु एव दृश्यते इत्यर्थः। अतः व्यवहारे तावत् एते नवलकाराः लट् लिट् लुट् लृट् लोट् लङ् लिङ् लुङ् लृ इति। तत्र लिङ् इत्यत्र पुनः विध्यादौ लिङ् आशीर्लिङ् इति, आशिषलिङ् इति लिङ् द्विविधः कृतः। अतः व्यवहारेपि वयं दशलकाराः इति वदामः। यद्यपि दशलकाराः इत्युक्ते लेटं स्वीकृत्य, लेट् लकारं स्वीकृत्य दशलकाराः भवन्ति, परन्तु लिङ् इत्यत्र लिङ् द्विविधः वर्तते, आशीर्लिङ् विधिलिङ् इति। अतः तद् लिङ् द्वयं, यतोहि रूपं भिन्नं भवति, अतः तद् रूपद्वयं लिङ् द्वयं यदि स्वीकुर्मः तर्हि व्यवहारेपि दशलकाराः भवन्ति इति सामान्यरूपेण वयं व्यवहारं कुर्मः। अतः लेट् इति वेदे एव, न तु लोके। एवम्।
इदानीम् एकैकं लकारम् अवगच्छामः। किमर्थम् इत्युक्ते अस्माभिः एकैकं लकारम् आश्रित्य प्रयोगः करणीयः अस्ति। इदानीं नामपदपरिचयं क्रियापदपरिचयं च विज्ञाय अग्रे अस्माभिः प्रयोगः करणीयः अस्ति, वाक्यरचना कर्तव्या अस्ति। अतः तस्मात् पूर्वं प्रारम्भिकं ज्ञानं नाम नामपदं किं भवति, तस्य आरम्भः कथं भवति, तस्य स्वरूपं किं भवति इति अस्माभिः अधीतम्। एवमेव क्रियापदविषये अपि इदानीम् अधीयन्तः स्मः अथवा अधीयानाः स्मः। तत्र इदानीं प्रथमः लकारः वर्तते दशसु लकारेषु लट्। लट् इत्युक्ते कश्चन प्रत्ययः। कस्मिन् अर्थे भवति, कदा भवति इति चेत् तत्र वर्तमाने लट् इति अष्टाध्याय्यां पाणिनीयं सूत्रं 32123 इति तस्य सूत्रस्य संख्या। तृतीयाध्याये द्वितीयपादे त्रयोविंशत्यधिक-100तमं सूत्रम्। वर्तमानक्रियावृत्तेः धातोः लट् स्यात् इति सूत्रस्य अर्थः। यदि क्रिया नाम धातुः, क्रियावाचकः धातुः इति चिन्तयन्तु, यतोहि धातोः एव प्रत्ययो भवति। यदि धातुः वर्तमानकाले वर्तते, इदानीम् उदाहरणार्थं पठ इति धातुः अस्ति। पठ इति धातुः इदानीं कस्मिन् काले अस्माभिः विवक्ष्यते इति चेत् वर्तमानकाले। अहम् इदानीं पठ धातुं वर्तमानकाले प्रयोक्तुम् इच्छामि इति प्रयोक्तुः यदा वर्तमानकालार्थः इष्टः तदा अनेन सूत्रेण लट् इति प्रत्ययो भवति, लट् लकारो भवति। यतोहि यथा नामशब्दविषयेपि पूर्वमुक्तं राम इति प्रातिपदिकं, तत्र राम इति कर्ता भवितुं शक्यते, कर्म भवितुं शक्यते, सम्प्रदानम् अपादानम्, एवं राम इति प्रातिपदिकस्य भिन्न भिन्न कारकाणि अथवा भिन्न भिन्न अर्थाः भवितुं शक्यन्ते। तत् कदा ज्ञायते इति चेत् राम सुरामः इति वदामः तर्हि कर्ता इति ज्ञायते। राम अं रामम् इति अं प्रत्ययं योजयामः तर्हि कर्म इति ज्ञायते। तथैव अत्रापि पठ इति धातुः मूलस्वरूपं पठति पठतः पठन्ति अपठत अपठताम् अपठन् इति सर्वत्रापि पठ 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 इति धातुः सामान्यः। अतः पठनक्रिया इति सर्वत्र सामान्य। परन्तु पठनक्रियापि क्रिया कस्मिन् काले, इदानीं वा अनन्तरं वा पूर्वं वा इति कालार्थः अथवा आज्ञाद्यर्थः यदि विवक्ष्यते तदा एते प्रत्ययाः भवन्ति। इदानीं पठ धातुः अस्ति, अहं वर्तमानकाले प्रयोक्तुम् इच्छामि, तदा तर्हि कः प्रत्ययः करणीयः इति चेत् सूत्रं वदति यदि वर्तमानकालम् इच्छति धातोः तर्हि लट् भवति। अतः पठति, लिखति, हसति एवं रूपेण रूपाणि भवन्ति इति एतत् सूत्रं वदति। अतः पठति इति वदामश्चेत् वर्तमानकालः इति ज्ञायते। यतोहि तत्र लट् कृतः, अनन्तरं लट् इत्यस्य स्थाने तिप् इत्यादयः तत्र प्रत्ययाः कृताः, आदेशाः कृताः, भवति भवतः भवन्ति इत्यादीनि रूपाणि सिद्ध्यन्ति। एतद् अनन्तरं वयं पठिष्यामः। अतः प्रथमः लकारः लट् लकारः। लकारः लकारः इति किमर्थं वदामः, सर्वत्रापि ल ल ल इति सामान्यरूपेण वर्तते। अतः दशलकाराः इति वदामः। लट् लिट् लुट् सर्वत्रापि सामान्यरूपेण किमस्ति, लकारः अस्ति। अतः दशलकाराः इति वदामः। दशलकाराः इत्युक्ते तत्र लट् लिट् एवं रूपेण भिन्नाः एव सन्ति, न तु एक एव लकारः। अतः दशलकाराः इत्युक्ते टितः षट् ङितः चत्वारः इति आहत्य भवन्ति दश। एवं वर्तमानार्थे लट् लकारः भवति इति सूत्रस्य अर्थः। वर्तमानकालः इत्युक्ते कदा भवति इति तत्र भूषणसारे एकं लक्षणमुक्तं।
प्रारब्ध अपरिसमाप्तत्वं भूत भविष्यत् भिन्नत्वं वा वर्तमानत्वं। वर्तमानकालः इत्युक्ते कदा भवति? कार्यं प्रारब्धं परन्तु न समाप्तं, तदेव वर्तमानत्वं, स एव वर्तमानकालः। इदानीं वयं पठन्तः स्मः, अतः पठामः, पाठयामः इति वदामः। किमर्थमिति चेत् पठनक्रिया न समाप्ता, परन्तु पठनक्रिया आरब्धा अस्ति। अतः प्रारब्ध अपरिसमाप्तत्वं, प्रारब्धमस्ति परन्तु न समाप्तं, तादृशः यः कालः, तावदवधिकः यः कालः, तस्यैव वर्तमानकालः इति उच्यते। भूतभविष्यत् भिन्नत्वं वा एतत् ज्ञायते। भूतकालोऽपि नास्ति, भविष्यत्कालोऽपि नास्ति, तर्हि अवशिष्टः कालः कः इत्येतत् वर्तमानकालः इति। कालाः त्रयः सन्ति, वर्तमानकालः, भूतकालः, भविष्यत्कालः इति। तत्र भूतोऽपि नास्ति, भविष्यदपि नास्ति इति चेत् अवशिष्टः कः इति चेत् वर्तमानकालः। एवं रूपेण प्रारब्ध अपरिसमाप्तत्वं भूतभविष्यत् भिन्नत्वं वा वर्तमानत्वम् इति वर्तमानकालस्य किञ्चन लक्षणं प्रतिपादितम्। उदाहरणं चैत्रः पचति, चैत्रः पचति। अत्र पच धातुः लट् इति लकारः भवति, तस्य स्थाने ति इति भवति। नाम तिप् तस् झि इत्यादि ये प्रत्ययाः अग्रे अस्माभिः वक्ष्यन्ते, ते प्रत्ययाः तत्र भवन्ति, पचति इति रूपं भवति। अतः चैत्रः पचति इत्युक्ते चैत्र पकाता है, चैत्रः चैत्र पकारः है इति अर्थः। प्रेजेंट टेंस, तत्र प्रेजेंट कंटिन्यूअस टेंस इत्यादि चैत्रः पचन् वर्तते, पचमानः वर्तते, एवं रूपेण तत्र किञ्चित् भेदं वयम् अनन्तरं पठिष्यामः। सामान्यरूपेण प्रेजेंट टेंस वर्तमानकालः इत्युक्ते अयं भवति, चैत्रः पचति इति प्रारब्ध अपरिसमाप्तत्वं वर्तमानकालत्वम् इति यदा अर्थः विवक्ष्यते, तादृशसन्दर्भे अनेन सूत्रेण लट् लकारः भवति। पचति, पठति, लिखति इत्यादि रूपाणि सिद्ध्यन्ति। तत्र पुनः परस्मैपदम् आत्मनेपदम् इति भेदः अस्ति, तस्मिन् विषये अचिरादेव पठामः। एवं प्रथमस्य लकारस्य सामान्यं स्वरूपम्। इदानीं द्वितीयः लकारः भवति लिट्, लट् लिट्, परोक्षे लिट् इति नियमः, सूत्रम्। परोक्षकालः कः? अक्षणोः परं यद् अस्माकं नेत्रयोः पुरतः न सञ्जातं, यत् वयं साक्षात् न जानीमः, प्रत्यक्षतया वयं न दृष्टवन्तः, तादृश सन्दर्भे लिट् लकारस्य प्रयोगो भवति। अहं ह्यः कक्षायां बभूव एवं प्रयोगः न शक्यते, यतोहि ह्यः अहम् आसम्, अहं जानामि, मम अस्तित्वं तु अहं जानामि, अतः अहम् आसम् इति वा एवं वक्तव्यं, बभूव इति प्रयोगः न भवति। यतोहि स्वस्य विषये अथवा कश्चित् छात्रः अस्ति, ह्यः कक्षायां बभूव अथवा गतवर्षे कक्षायां बभूव एवं रूपेण वक्तुं न शक्यते, यतोहि सः साक्षात् कृतवान्। यदि साक्षात् न कृतवान्, ऊहया वदति चेत् तदा शक्यते। इदानीं रामः बभूव इति वयं वदामः, रामायणादिषु पश्यामः, पठामः। यतोहि रामः कदा आसीत्, कथमासीत्, कस्मिन् देशे आसीत् इति एतत् सर्वं वयं ग्रन्थादिकं पठित्वा अथवा अभियुक्तेभ्यः श्रुत्वा, ज्येष्ठेभ्यः श्रुत्वा एव जानीमः, न तु वयं साक्षात् दृष्टवन्तः। अतः रामः बभूव, रामः अयोध्यायां बभूव इत्यादि प्रयोगान् कर्तुं शक्नुमः, यतोहि अस्माकं नेत्रयोः पुरतः एषा घटना अथवा अयं रामः नास्ति। अतः तत्र लिट् लकारस्य प्रयोगः क्रियते। अक्षणोः परं भूतानद्यतन परोक्षार्थवृत्तेः धातोः लिट् स्यात् इति सूत्रस्य अर्थः। नाम भूतकालः भवेत्, अनद्यतनकालः भवेत्, भूत अनद्यतन परोक्ष। भूतकालः पुनः अद्यतनमपि न भवेत्,
नाम इदानीम् अद्य अद्यतनम् इत्युक्ते अद्य यत् जातं तद् न भवेत्। नाम प्रातःकाले उपाहारः बभूव इति वक्तुं न शक्यते। प्रातःकाले अहं कक्षायां बभूव इत्यपि प्रयोगः न शक्यते। अद्यतनम् अपि न भवति, परन्तु भूतकालः भूते पास्ट टेन्स भूते जातं स्यात्, अक्ष्णोः पुरतः अपि न जातं स्यात्। भूत अनद्यतन परोक्ष अर्थे विद्यमानात् धातोः लिट् लकारः भवति इत्यर्थः। परोक्षः नाम कः इति चेत् तत्र भूषणसारे एवं लक्षणमुक्तं। साक्षात् करोमि इत्येतादृश विषयताशालि ज्ञान अविषयत्वं। साक्षात् करोमि नाम अहं साक्षात् पश्यामि, साक्षात्कारं करोमि इति एतादृश विषयस्य यः यद् विषयस्य यद् ज्ञानम् अथवा यः विषयः न भवति, एतादृशस्य पदार्थस्य यः विषयो न भवति, स एव परोक्षः। अहं साक्षात् करोमि, साक्षात् कृतवान् इति एतादृशस्य अर्थस्य विषयो यः न भवति, स एव परोक्षः। उदाहरणं रामः अयोध्यायां बभूव। रामस्य विषये सर्वे जानन्ति, परन्तु रामं कः दृष्टवान्? केऽपि न दृष्टवन्तः, कोऽपि न दृष्टवान्। परन्तु अस्माकम् आस्था वर्तते, ग्रन्थादिभ्यः वयं पठितवन्तः, ज्येष्ठेभ्यः श्रुतवन्तः, तर्हि तत्र प्रमाणादिकमपि वर्तते, परन्तु अस्माभिः साक्षात् न कृतं। वयं साक्षात् रामं न दृष्टवन्तः। अतः तादृश वस्तूनां पदार्थानां विषयाणां प्रयोगे लिट् लकारस्य उपयोगं कर्तुं शक्नुमः, उपयोगं कुर्मः। अतः अक्ष्णोः परम्, अक्ष्णोः पुरतः यद् न जातं तादृशमेव भवति परोक्षार्थत्वेन विवक्षितम्। अतः कदाचित् भ्रमवशात् बहवः प्रयोगं कुर्वन्ति। रामः नाम कश्चित् छात्रः बभूव, कश्चित् छात्रः गतसप्ताहे बभूव इति एवं वदन्ति ज्ञात्वा। तस्य छात्रस्य विषये ते जानन्ति, तथापि बभूव इत्यादि प्रयोगान् कुर्वन्ति, तत्र दोषो भवति। अतः लिट् लकार प्रयोगविषये एतद् अवधातव्यम्। अक्ष्णोः परं यद् न जातं, यत् वयं साक्षात् न कृतवन्तः, साक्षात् न दृष्टवन्तः, तादृशपदार्थविषये लिट् लकारस्य प्रयोगः करणीयः इति तात्पर्यम्। एतत् लिट् लकारस्य सामान्यं स्वरूपम्। इदानीं लुट् इति तृतीयः लकारः अनद्यतने लुट् इति सूत्रेण विधीयते। भविष्यति अनद्यतनेऽर्थे धातोः लुट् स्यात्। अद्यतनं न भवेत्। अद्यतनं न भवेत् इत्युक्ते भूतकालः अपि भवितुमर्हति, भविष्यत्कालः अपि भवितुमर्हति। अद्यतनकालः न भवेत्। अद्यतनं दिनं न भवेत् इत्युक्ते ह्यस्तनं भवितुमर्हति, श्वस्तनं भवितुमर्हति। अत्र किं विवक्षितम् इत्युक्ते ह्यस्तनं न विवक्षितं, श्वस्तनं नाम भविष्यत्कालः विवक्षितः। परन्तु अद्यतन भविष्यत्कालः न स्यात्, अनद्यतन भविष्यत्कालः स्यात्। अनद्यतन भविष्यत्कालः इत्युक्ते श्वः आरभ्य इति तात्पर्यम्। ह्यः भविष्यत्कालस्तु न भवति, भूतकाल एव। अतः श्वः आरभ्य श्वस्तन विषय प्रयोग संदर्भे लुट् लकारस्य प्रयोगं कर्तुं शक्नुमः। अत्रापि बहूनां सम्भ्रमो भवति। अद्य कक्षा भविता इति केचन प्रयोगं कुर्वन्ति, तत्रापि भ्रमवशात् भवति। अद्य कक्षा भविता इति प्रयोगो न भवति। श्वः कक्षा भविता अथवा अग्रिमसप्ताहे कक्षा भविता, अग्रिमवर्षे कालान्तरे कक्षा भविता इति वक्तुं शक्यते। परन्तु अद्यापि भविष्यत्कालः अस्ति। अद्य रात्रौ कक्षा भविष्यति इति प्रयोगः एव। अद्य रात्रौ कक्षा भविता इति एतादृश प्रयोगः न शक्यते। यतोहि
भविष्यति अनद्यतनेऽर्थे धातोः लुट् स्यादिति सूत्रस्य अर्थो वर्तते। अनद्यतने लुट् इत्येव सूत्रम्। अद्यतनं न भवेत्। अद्यतनम् इत्युक्ते 12 to 12 इति यदि स्वीकुर्मः, अद्यतन कालमानानुसारं ह्यः रात्रौ 12 अद्य रात्रौ 12 एकम् अद्यतनं दिनम् इति यदि स्वीकुर्मः, तर्हि आफ्टर् 12 अनन्तरं 12 श्वः यः कालः भवति सः अनद्यतन भविष्यत्कालो भवति। तदा एतस्य लुट्लकारस्य प्रयोगं कर्तुं शक्नुमः। श्वः कक्षा भविता, श्वः कार्यं कर्ता करिष्यति इति तात्पर्यम्। अतः लुट्लकारस्य प्रयोगसन्दर्भे अद्यतनं त्यक्त्वा प्रयोगः करणीयः। अयं विषयः अस्माभिः अवधातव्यः। अत्र वयम् अधिकतया दोषं कुर्मः अथवा प्रयोगमेव न कुर्मः। यदि यत्र सन्देहः भवति तत्र वयं प्रयोगमेव न कुर्मः, त्यजामः। तर्हि भविष्यत्कालस्तु अस्ति आपद्बान्धवः। भविष्यति, अद्य कक्षा भविष्यति, श्वः भविष्यति, कालान्तरे भविष्यति, तदा भविष्यत् सामान्यस्यैव प्रयोगम् अधिकतया वयं कुर्मः। यतोहि यत्र काठिन्यमस्ति तत्र वयं पलायनं कुर्मः। तद्वत् अत्रापि अधिकतया लुट्लकारस्य प्रयोगं वयम् एतदर्थमेव न कुर्मः, यतः अद्यतन अनद्यतन विषयः स्मर्तव्यो भवति। भविष्यति, पठिष्यति, लिखिष्यति चेत् पञ्चनिमेषानन्तरमपि भविष्यति करिष्यति, श्वः अपि करिष्यति भविष्यति, एवं रूपेण सिंपल फ्यूचर टेन्स तद् सामान्य भविष्यत्कालः यः भवति तस्य प्रयोगं कदापि कर्तुं शक्नुमः इति कृत्वा अधिकतया वयं भविष्यत्कालस्य प्रयोगं कुर्मः, नाम लृट् लकारस्य प्रयोगं कुर्मः। अपि तु लुट् लकारस्यापि प्रयोगः अस्माभिः करणीयः। नो चेत् प्रयोगं न कुर्मः सः लकारः एव कालान्तरे लुप्तो भवेत्। किमर्थं सः कालः भविष्यत्कालेनैव साधयितुं शक्यते। लुट् लकारस्य प्रयोगः कुतः इति एतादृशप्रश्नाः अग्रे उद्भवितुं शक्यन्ते। अतः एतादृशसन्दर्भं मनसि निधाय अस्माभिः लुट् लकारस्यापि प्रयोगः करणीयः। तन्निमित्तम् अद्यतन भिन्न भविष्यत्कालः स्मर्तव्यः। छात्रः श्वः कक्षायां भविता, कक्षाम् आगन्ता, एवं रूपेण अद्यतनं त्यक्त्वा श्वः, परश्वः, प्रपरश्वः, अग्रिमसप्ताहे, अग्रिममासे, अग्रिमपक्षे, अग्रिमवर्षे, एवं रूपेण अद्यतनं विहाय भविष्यत्काले कदापि अस्य लुट् लकारस्य प्रयोगं कर्तुं शक्नुमः। अतः कंडीशन किं, नियमः कः इत्युक्ते अद्यतनं विहाय भविष्यत्काले कदापि अस्य लकारस्य प्रयोगः कर्तुं शक्यते इति तात्पर्यम्। एवं लृट् लकारः चतुर्थो वर्तते लृट्। लृट् लकारः लृट् शेषे च इति, नाम भविष्यति काले यदि क्रिया वर्तते, धातुः वर्तते, तदा लृट् लकारस्य प्रयोगः क्रियते। क्रियार्थायां क्रियायां सत्याम् असत्यां तस्य अत्र विषयः मास्तु। असत्यां सत्याम् इति उक्तं तर्हि तस्य तावद् महत्त्वं नास्ति। नाम भविष्यति काले, सामान्य भविष्यति काले लृट् लकारस्य प्रयोगः करणीयः। भविष्यत्कालः इत्युक्ते कदा? इदानीं भविष्यति, कक्षा भविष्यति, भोजनं भविष्यति, निद्रा भविष्यति, सूर्योदयः भविष्यति, एवं रूपेण अस्य तथा निर्बन्धः नास्ति। अद्य न भवेत् अथवा भवेत् इति एतादृशः निर्बन्धः नास्ति। कदापि भविष्यत्काले नाम फ्यूचर टेन्स इति अर्थे कदापि अस्य प्रयोगः अस्माभिः कर्तुं शक्यते। लृट् शेषे च इति सूत्रेण छात्रः कक्षाम् आगमिष्यति, छात्रः कक्षायां श्वः भविष्यति अथवा अद्य भविष्यति, अद्य कार्यक्रमः भविष्यति, एवं रूपेण सामान्य भविष्यति काले अस्य लृट् लकारस्य प्रयोगं वयं कुर्मः। पञ्चमः अस्ति लेट् लकारः। महोदय प्रश्नः अस्ति, भवान् उक्तवान् श्वः आगमिष्यति, परन्तु पूर्वम् उक्तमासीत् अनद्यतन इति
कृते तु अनद्यतने अनद्यतने लुट् भवति, लुट् भवति, तर्हि अद्यतने श्वः अनद्यतने सामान्ये लृट् भवति। अद्यतने वा भवतु अनद्यतने वा भवतु भविष्यति काले लृट् भवति। अतः भविष्यति लृट् इति यः लकारः सः सामान्यः, सः अद्य तर्हि वा श्वः, भवतु श्वः। परन्तु यदि श्वः वदामः तर्हि तत्तु अनद्यतन अभवत्, तर्हि तदा लुट् लकारस्य प्रयोगं कर्तुं शक्नुमः। लुट् लकारस्यैव शुद्धं वा अथवा न एव इति नास्ति, लुट् लकारस्यैव इति नास्ति, लुट् लकारस्यापि। अस्तु, लुट् लकारः अवश्यं प्रयोक्तुं शक्यते, परन्तु लृट् लकारस्य अपवादः नास्ति। यत्र लुट् भवति तत्र लृट् न भवति इति नियमः नास्ति। अतः श्वः भविता श्वः भविष्यति उभयथापि शुद्धं, परन्तु अद्य भविता इति अशुद्धम्, अद्य भविष्यति इति शुद्धम्। अयं भेदः। अस्तु, धन्यवादः। तत्रैव वयं बहुधा सन्दिहानाः भवामः। कारणम् एतदेव, अनद्यतनकालं कदाचित् न स्मरामः, अतः दोषं कुर्मः। तदर्थम् अद्यतनानद्यतन कालस्य अर्थः अस्माभिः ज्ञायते चेत् लुट् लकारस्य प्रयोगः कदा करणीयः इति झटिति स्मर्यते। अयं भेदः। लेट् लेट् वेदे अयं वैदिकः लकारः, न तु लौकिकः। लोके अस्य प्रयोगो नास्ति। केवलं सामान्यतया एकम् उदाहरणं स्वरूपं वदामि। विद्यादौ हेतुहेतुमुद्भावादौ च धातोः लेट् स्यात् छन्दसि, नाम वेदे। छन्दसि इत्युक्ते वेदे इत्यर्थः। वेदे विद्यादिषु अर्थेषु हेतुहेतुमद्भावादिषु अर्थेषु, नाम कार्यकारणभावादिषु अर्थेषु लेट् भवति। तत्र भिन्नभिन्नसूत्राणि सन्ति। सामान्यतया लेट् लकारं विधातुम् एतत् सूत्रमस्ति लिङ्गर्थे लेट्, नाम लिङ् लकारस्य यः अर्थः स एव अर्थः, सः अपि इति तात्पर्यं, सः अर्थः लेट् लकारस्य इति तात्पर्यं। तत्र मन्त्रादिषु सन्दर्भानुसारं लिङ्गाद्यर्थाः भवन्ति, परन्तु द्रष्टुं सः लकारः वर्तमानवत् दृश्यते अथवा भविष्यत् कालवत् दृश्यते, भूतकालवत् दृश्यते, परन्तु अर्थस्तावत् भूतकालोऽपि नास्ति, भविष्यत्कालोऽपि नास्ति, वर्तमानकालोऽपि नास्ति। तत्र काल अर्थः कः इत्युक्ते विद्यादयः अर्थाः। भवाति पताति इति वर्तते। भवाति इत्युक्ते भवति इति अर्थः नास्ति, पताति इत्युक्ते पतति इति अर्थः नास्ति। तत्र विद्यादिषु अर्थेषु भवति प्रयोगः। प्रण आयोगुं शितारिषत् इति तारिषत् त्रिधातोः रूपं भूतकाले दृश्यते अभवत् इतिवत्, परन्तु नास्ति लेट् लकारः। अतः आर्षप्रयोगे, क्षम्यतां महोदय, आर्षप्रयोगे तत् लकारस्य प्रयोगं भवति। आर्षप्रयोगः इति अस्माभिः प्रयुज्यमानः शब्दः भिन्नः। यथा आर्षकाव्यम् इति रामायणं महाभारतं पुराणादीनि इति वदामः। तद् वेदतुल्यानि न तु वेदाः। पुराणं वा पुराणानि वा अथवा रामायणं वा महाभारतं वा वेदः नास्ति, परन्तु वेदतुल्यत्वं, सूत्राणामपि वेदतुल्यत्वम् अस्ति। अतः आर्षप्रयोगः इति वयं, नाम ऋषीणां प्रयोगः इति वदामः। अत्र तु साक्षात् वेदः एव, अत्र तु ऋषिः नास्ति, अत्र साक्षात् वेदः, साक्षात् ब्रह्मस्वरूपः वेदः। अतः अत्र आर्षप्रयोगः इति नास्ति, तत्र नियमः अस्ति, नाम वैदिकसूत्राणि सन्ति, वैदिकनियमाः सन्ति। तत्र आर्षप्रयोगः इत्युक्ते इदानीं सत्यमेव जयते इति अस्ति। सत्यमेव जयते इति उपनिषद्वाक्यं। जयते इति व्यवहारे न भवति, जयति इत्येव भवति। विजयते इति भवति, विपराभ्यां जयेः इति आत्मनेपदं भवति, विजयते। परन्तु केवलं जयते इति व्यवहारे न भवति। सः युद्धे जयते इति प्रयोगः न शक्यते व्यवहारे। सः युद्धे जयति अथवा सः युद्धे विजयते इत्येव वक्तव्यं। क्वचित् पुराणादिषु जयते इत्यपि प्रयोगः दृश्यते, तत्र समाधानं वदामः आर्षप्रयोगः। यथा इदानीं उपनिषदि दृश्यते सत्यमेव जयते, तर्हि आर्षप्रयोगः इति वदामः। ऋषिप्रणीतः प्रयोगः इत्यर्थः। धन्यवादः।
महोदय हा, सर्वत्र हेतु हेतुमत भावे हम्म, एकम् उदाहरणं भवति तदाधारीकृत्य। तस्य अग्रे उदाहरणं वदामि। लृङ् लकारस्य यदा उदाहरणं वदामि, इदानीं वैदिकस्य इदानीं न स्मरामि, परन्तु व्यवहारस्य उदाहरणम् अग्रे वदिष्यामि। इदानीमेव लृङ् लकारस्य निरूपणावसरे तत्र हेतुभावाद्यर्थः वर्तते। तस्यैव लेट् लकारस्य प्रयोगः अस्माभिः न हम्म, क्रियते, परन्तु इदानीं कालांशे किमपि ज्ञानं स्यात् हम्म, लेट् लकारम् अधिकृत्य। अवश्यम् अवश्यं। लेट् लकारस्य अत्र अस्ति खलु, भवाति पताति अस्तु, उदाहरणानि सन्ति। तामेव संयुज्य प्रयुज्य वाक्यानि भवन्तु द्वित्राणि। एतत्तु अस्माभिः प्रयोक्तुं न शक्यते, यतोहि वैदिकः लकारः खलु। अतः वेदे मन्त्राः ये सन्ति तत्र प्रयुक्ताः, तेषामेव प्रयोगं वयं कर्तुं न शक्नुमः। अपि तु नवीनतया वयं लेट् लकारस्य प्रयोगं कर्तुं न शक्नुमः, यतोहि अयं लकारस्तावत् वैदिकः। उदाहरणं वेदे तु उदाहरणानि वर्तन्ते न। सत्यं सत्यं वर्तन्ते। एतदेव भवाति पताति इति केवलं क्रियापदं स्वीकृतं, मन्त्राः सन्ति। दधिक्रावणो अकारशं जिष्णोरश्वस्य वाजिनः प्रण आयोगं शितारिषत् इति आगच्छति खलु। प्रण आयोगं शितारिषत् इति तत्र मन्त्रे आयाति। एवमेवं मन्त्राः सन्ति, तत्रत्यम् एकं नाम केवलं क्रियापदं स्वीकृतं। मन्त्रगतानि उदाहरणानि एव एतानि, न तु मया वा अथवा अन्य ग्रन्थकारेण वा रचितम् उदाहरणम् एतत् नास्ति। नाम व्यवहारे एतद् उदाहरणं प्रयोक्तुं न शक्यते, यतोहि लेट् लकारस्तावत् वैदिकः। अतः वेदे एव अस्य प्रयोगो भवति, न तु लोके। गुरुदेव प्रणमामि। हिमांशुः वदामि। यथा हि भवन्तः उक्तवन्तः लेट् लकारस्य प्रयोगः तत्र वेदेषु क्रियते, सम्यक्। परं यथा हि तारिखत् भवन्तः पठन्ति तारिषत् मूर्धन्यषकारं, वयं वैदिकाः खत् पठामः। अत्र उत्तरभारतीयाः वयं खत् पठामः, शकारं वयं खकारं पठामः। यदि वयम् अस्य अर्थं निष्कासयामः तर्हि अर्थमस्य मूर्धन्यषकारेण आयाति वा खकारेण आयाति? इदं मम प्रश्नः। यथा हि आयुग्गं खितारिखत् एवं वयं वदामः, भवन्तः वदन्ति आयुग्गं खितारिषत्, तस्य अर्थः मूर्धन्यषकारेण वयं निष्कासयामः वा मूर्धन्य खकारेण वयं निष्कासयामः? वेदभेदात् भवतां शुक्लयजुर्वेदः खलु। आम् आम्। शुक्लयजुर्वेदे सहस्रशीर्षः तदेव। ऋग्वेदे यजुर्वेदे च तत्र मूर्धन्यषकारत्वम् उच्यते। सहस्रशीर्षा पुरुषः, सहस्राक्षः सहस्रपात् इति, परन्तु तत्र सहस्रशीर्षा पुरुखः इति शुक्लयजुर्वेदे उच्यते। अतः वेदभेदात् पाठभेदः अस्ति। न गुरुजी, मम प्रश्नः एवम् आसीत्, यथा हि सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपातः एते चत्वारि नामाः सन्ति भगवान् विष्णोः। एवं वयम् अर्थं स्वीकुर्मः। यथा हि वेदं परित्यज्य वयं वदामः षड्दर्शन, परम् उत्तरभारतीयाः वयं वदामः खड्दर्शन। एवं प्रान्तभेदत्वात्। तर्हि अस्य अर्थं वयं कथं स्वीकुर्मः, खकारेण शकारेण वा? एवं मम प्रश्नः एवम् आसीत्। उभयथापि यथा व्युत्पत्त्यनुसारम् इदानीं भवद्भिः वेदे सहस्रशीर्षा इत्यत्र शकारस्य स्थाने खकारः भवद्भिः उच्यते, अस्माभिः शकारस्य स्थाने न खकारस्य स्थाने शकारः उच्यते। तर्हि तस्यापि व्युत्पत्तिः तथैव भवति, अर्थभेदो न भवति। अर्थस्तावत् उच्चारणं सहस्रशीर्षा एवमेव अर्थः आयाति व्युत्पत्तिः। अर्थः स एव, परन्तु पाठभेदः वेदभेदः। धन्यवादाः धन्यवादाः धन्यवादाः। अवश्यं सर, शिक्षाशास्त्रे एवं लिखितम् अस्ति, कुत्र शाखायां फकार इति पठितव्यं, कुत्र शकार इति, परन्तु अर्थागमः तु शकारेण भविष्यति इति वयं वदामः। ते तावत् खकारस्य अर्थम् इति वदन्ति खलु।
नाम अर्थागमस्तु इदानीं शकारेण एव भवति सत्यं सत्यं व्युत्पत्ति अवश्यं जोगात्। सत्यम् इदानीं तदेव सर्वत्र षण्मुख खण्मुख इति तत्र उच्यते षकारस्य स्थाने खकारः। कदाचित् प्रक्रियायाम् अयं क्लेशः भवितुमर्हति। नाम इदानीं सन्ध्यादिषु विषयेषु यथा वभयोरभेदः ओरिस्सादिषु प्रान्तेषु ब इति उच्यते। वङ्गप्रदेशे कलिङ्गप्रदेशे वकारस्य बकारः वाली बाली तादृश प्रदेशभेदः अपि नाम प्रदेशभेदात् पाठभेदः अपि अस्ति। शीर्षः इदानीं मूर्खः इति चेत् अस्माभिः किं वक्तव्यं मूर्षः इति वक्तव्यं वा? तैः मूर्खः इति उच्यते, अस्माभिः मूर्षः इति न उच्यते, मूर्खः इति उच्यते। अतः क्वचित् प्रदेशभेदादपि वर्तते, वेदभेदः प्रदेशभेदः उच्चारणभेदः। तदा कथं वयं जानीमः महोदय विच उच्चारण इज बेटर एवं कथं वयं जानीमः? नाम तत्र उत्कर्षत्वम् अपकर्षत्वम् एवं नास्ति, उभावपि पाठौ समानं प्रामाणिकौ। तत्र शुक्लयजुर्वेदस्य कुले अथवा तत् परम्परायां सम्प्रदाये च ये आगताः तेषां तद् नियमानुसारं तदेव शुद्धं, तद् अशुद्धम् इति अस्माभिः वक्तुं न शक्यते। द्वयमपि शुद्धं तत्तत् सम्प्रदायानुसारं, यतोहि अर्थः अपि न भिद्यते, अर्थः अपि समानः एव, परन्तु वर्णभेदः उच्चारणभेदः अस्ति। अर्थस्तावत् स एव। सहस्रशीर्षा इत्युक्ते सहस्रशीर्षा इत्युक्ते अपि समानः अर्थः। सहस्रशीर्षा इत्युक्ते शीर्षा इत्युक्ते अपर एव अर्थः भवति इति नास्ति, स एव अर्थः, परन्तु तदेव वेदभेदात् उच्चारणभेदात् तथा उच्यते। षकारस्य स्थाने ककारः, ककारस्य स्थाने षकारः इति। अस्माभिः षकारत्वेन व्युत्पत्तिः दृश्यते, तैः खकारत्वेन व्युत्पत्तिः दृश्यते। अर्थभेदः न भवति, केवलं वर्णभेदः, शब्दभेदः तावदेव। अतः द्वयमपि शुद्धमेव, तत्र अशुद्ध विषयः नास्ति। इदानीं श्रीमन् एक संशयः अस्ति। वेदाद् न अस्माकं वाल्मीकिरामायण बालकाण्डे वालिनश्च बलं तत्र कथयामास वानर इति वदति। वालिनश्च बलं तत्र बालिः इति वदति, वालिः, किन्तु समीपपदं बलम् इति अस्ति। तत्र बलम् अस्ति किन्तु बालिः नास्ति, तस्य कारणं किम्? वाली इति नामम् उपयुज्यते, बलम् इति पदमपि उपयुज्यते, बगारं। तदेव वालिनः अथवा बालिनः कस्मिन् विषये भवत्याः प्रश्नः? वर्णविषये वा? वर्णविषये। वाली इति तत्र बलम् इति वदति चेत् बालिः इति बगारमपि उपयोक्तुं शक्यते किल, वर्णः। अत्र किन्तु वाल्मीकिरामायणे वालिः इत्येव उक्तमस्ति। न, तत्तु वयं वदामः, अन्ये केचन वदन्ति, ये बाली इति वदन्ति ते बालिनम् इति लिखन्ति। येषाम् उच्चारणे वालिशब्दे बकारः अस्ति ते बालिनम् इत्येव पठन्ति। अस्ति, किन्तु अत्र वयं केरलीयाः अपि बालिः इत्येव वदति, बाली सुग्रीवादयः, किन्तु अस्माकं गीता प्रेस् अस्ति किल, ततः आगतः अस्ति। अस्मिन् ग्रन्थे अपि वालिः इति आगतम्। इदानीं तद् दोषः वा अस्माकं बालिः इति पठितुं शक्यते? कर्णाटकेषु वाली, आन्ध्रेषु अपि वाली इति उच्यते, वाली इति न उच्यते। मम संशयः यदस्ति चेत् यदा वयं पठामः तदानीं बालिनश्च बलं तत्र कथयामास वानरः इति पठितुं शक्यते वा, अथवा वालिनश्च बलं तत्र कथयामास वानरः इति वक्तव्यं वा? न, उभयोरभेदः इति कश्चन नियमः अस्ति। धातुपाठे उभयथापि पठितुं शक्यते। उभयोरभेदः इति प्रदेशभेदात् तत्र वकारः अपि भवति बकारोऽपि भवति। अतः वालिनः इत्यपि बालिनः इत्यपि द्वयमपि समानम्। अत एव एकं किञ्चित् हास्यं नाम अपहास्यं वा यत्किमपि, गुदवदनयोर्भेदः दन्तैरनुमीयते इति किञ्चन वाक्यं।
व वा ब वा इति कथं ज्ञातव्यम् इति चेत् तथा कश्चन एवं अतः देशभेदात् तत्र वकारस्य वा बकारस्य वा उच्चारणं क्रियते परन्तु दोषो नास्ति। तद् केवलं नामपदेषु वा वकार वयोरभेदः नामपदेषु केवलं वा सर्वत्रापि आगच्छति? क्रियाविषयेपि अमरकोशादिकं यदि पश्यन्ति तत्र बहुत्र लभ्यते। व्युत्पत्तिसन्दर्भे वकारस्य स्थाने बकारम् अथवा बकारस्य स्थाने वकारं प्रयुज्य व्युत्पत्तिं दर्शयन्ति। अतः नामपदेपि नास्ति, क्रियापदेपि वर्तते। अस्तु अस्तु, धन्यवादः। षष्ठः लकारः वर्तते लोट्। लोट् च इति सूत्रमस्ति। लोट् च, लोट् लकारः कस्मिन् अर्थे भवति इति चेत् अत्र भूत भविष्यद् वर्तमानकाले नास्ति, विध्यादिषु अर्थेषु। विध्यादिषु इत्युक्ते विधि निमन्त्रण आमन्त्रण अधीष्ट संप्रश्न प्रार्थना इति अग्रे आगमिष्यति लिङ्गलकारस्य निरूपणावसरे। विध्यादिषु अर्थेषु लोट् लकारः भवति इति। विधिलिङ् इति वयं वदामः, न केवलं विध्यर्थे अपि तु विधि निमन्त्रण आमन्त्रण अधीष्ट संप्रश्न प्रार्थना एतेषु अर्थेषु लोट् लकारस्य प्रयोगो भवति। छात्रः पठतु इति तत्र आदेशं कुर्मः, विधिं कुर्मः, भवान् पठतु इति तत्र आदेशः। कार्यक्रमम् आगच्छन्तु इति यदि सर्वकारीयकार्यक्रमः कर्मचारिणां कृते यदि आह्वानमस्ति तर्हि तत्र अनिवार्यता निमन्त्रणम् इति तस्य उच्यते। निमन्त्रणम् आमन्त्रणम् इति द्वयोः अर्थः भिन्नः। निमन्त्रणम् इत्युक्ते नियोगकरणं, कंपल्सरी। इदानीं सर्वकारीयकार्यक्रमो भवति, वयं सर्वकारीयकर्मचारिणः, तर्हि अब्सेण्ट् भवामः तर्हि एक्शन् भवति। अतः तत्र नियोगः भवति, तत्र निमन्त्रणं भवति। आमन्त्रणं कुत्र भवति? विवाहादिषु कार्यक्रमेषु, अनौपचारिककार्यक्रमेषु आमन्त्रणं भवति। तत्र अनिवार्यता नास्ति, समयः अस्ति गच्छति, आनुकूल्यमस्ति गच्छति, नो चेत् न। अतः तद् आमन्त्रणं भवति। अतः आमन्त्रणपत्रिका निमन्त्रणपत्रिका इत्यत्र अर्थभेदः अस्ति। निमन्त्रणम् इत्युक्ते नियोगकरणं, कंपल्सरी इति चेत् अतः विवाहे कंपल्सरी वयं कर्तुं न शक्नुमः। कंपल्सरी भवान् आगच्छतु इति आर्डर् कर्तुं न शक्नुमः, निवेदनं कर्तुं शक्नुमः। सा एव तत्र प्रक्रिया भवति, व्यवहारो भवति। अतः विवाहकार्यक्रमम् आगच्छन्तु इति आमन्त्रणमेव भवति। सर्वकारीयकार्यक्रमम् आगच्छन्तु इति सर्वकारीयकर्मचारिणः प्रति यदि आह्वानं भवति तर्हि तत्र कंपल्सरी भवति, तत्र अटेण्डेन्स् भवति, एतत् सर्वं भवति। अतः तादृशसन्दर्भे निमन्त्रणं भवति। आमन्त्रणं कामचारानुज्ञां यथेच्छं, तस्य इच्छा अस्ति आगच्छति, नो चेत् नास्ति। अतः तत्र आमन्त्रणं भवति। विधि निमन्त्रण आमन्त्रण अधीष्ट, अधीष्टः इत्युक्ते सत्कारपूर्वकः व्यवहारः। पुत्रं पाठयतु इति पिता अध्यापकस्य सविधे गत्वा आर्डर् न करोति, आदरपूर्वकव्यवहारेण वदति मम पुत्रं भवान् पाठयतु इति। अतः अध्यापकस्य कृते आर्डर् कर्तुं न शक्यते, निवेदनमेव खलु कर्तुं शक्नोति। प्रार्थना अपि नास्ति, सत्कारपूर्वकव्यवहारः। प्रार्थना अग्रे वर्तते। संप्रश्न, विधि निमन्त्रण आमन्त्रण अधीष्ट संप्रश्न। संप्रश्नः इत्युक्ते इदं कर्तव्यं वा न वा इति सन्दिह्य अथवा विचार्य प्रश्नं कृत्वा अनन्तरं निर्धारणं क्रियते। तादृशसन्दर्भे अपि लोट् लकारो भवति। यथा किं भोः भवान् व्याकरणम् अधीयीत इति प्रयोगः अस्ति। नाम व्याकरणम् अध्येतव्यं वा न वा इति सन्देहे सति व्याकरणस्य उद्देश्येन किञ्चित् बलं, नाम व्याकरणं वा साहित्यं वा इति यदा आचार्यादिषु सन्दर्भेषु छात्राः सन्देहाः न भवन्ति, आप्शन् किं स्वीकर्तव्यं, व्याकरणं वा साहित्यं वा दर्शनं वा किमपि। तादृशसन्दर्भे अनन्तरं कश्चन निर्णयो भवति, यतोहि कश्चन एक एव विषयः स्वीकर्तुं शक्यते। तादृशसन्दर्भे संप्रश्नः भवति, किं भो भवान् व्याकरणम् अधीयीत, अथवा
नाम सम्प्रश्नः इत्युक्ते केवलं प्रश्नकरणं नास्ति, सम्यक्तया प्रश्नं कृत्वा तत्र निर्धारणं भवति। इदं कार्यं वा न वा इति विचिन्त्य विचार्य निर्धारणं भवति सम्प्रश्ने। अनन्तरं प्रार्थना याज्ञा, भगवतः सविधे अथवा गुरोः सविधे प्रार्थनां कुर्मः, भवान् कृपां करोतु देव वा गुरु, एवं रूपेण तत्र याज्ञा भवति, प्रार्थना भवति। एवं रूपेण विद्यादयः अनेके अर्थाः सन्ति, न केवलं विध्यर्थः। विधिलिङ्ग् इत्युक्ते केवलं विध्यर्थ एव नास्ति, विद्यादयः अर्थाः सन्ति, तेषु अर्थेषु लोट् लकारो भवति इति तात्पर्यम्। पुनः लङ् लकार, अनद्यतने लङ्। अनद्यतनम् इति भवन्तः जानन्ति एव, अद्यतनकालः न भवेत् परन्तु भूतकालः भवेत्। अनद्यतन भूतार्थवृत्तेः धातोः लङ्। भूतकाले लङ् लकारस्य प्रयोगः कर्तव्यः। कदा? अद्यतनं न भवेत्। अधिकतया वयं प्रयोगं कुर्मः अहम् आगच्छम्, कक्षां समाप्य आगच्छम्, आगतवान् इत्यर्थे। अद्यैव, ह्यः चेत् चिन्ता नास्ति, अद्यैव चेत् क्लेशः, यतोहि अद्यतनं न भवेत्। अधिकतया वयं प्रयोगं कुर्मः। वस्तुतः अनद्यतने लङ् इति कथनात् अद्यतनं न भवेत्। ह्यः कक्षायाम् अहम् अभवम् इति योग्यम्। अद्य कक्षायाम् अभूवम्, अभवम् इति न, अभूवम्। यतोहि भूते लुङ् इति अग्रे लुङ् लकारः भूतसामान्ये। यथा लुट् लकारः विशिष्टः, तद्वत् लङ् लकारः अपि विशिष्टः। अनद्यतने लुट्, अनद्यतने लङ्। अतः एतयोः द्वयोरपि लकारयोः वैशिष्ट्यमस्ति, परन्तु सामान्यतया वयं दोषं कुर्मः, यतोहि न जानीमः लङ् लकारस्य प्रयोगः कदा भवति इति चेत् वयं सामान्यरूपेण अद्य अभवत्, भोजनम् अभवत्, अभवत्, कदा? इदानीम्, अद्य इति भ्रमवशात् वयं कुर्मः भोजनम् अभूत् इति वक्तव्यं। भोजनम् अभूत् नाम अद्य चेत्, ह्यः चेत् चिन्ता नास्ति, ह्यः भोजनम् अभवत्, ह्यः कार्यम् अभवत्, कक्षा अभवत्, प्रयोक्तुं शक्यते। परन्तु अद्य इदानीं जातं चेत् तदा अभूत् इत्येव वक्तव्यं। भूतसामान्यस्य प्रयोगः कर्तव्यः। यथा लुट् लकारस्य प्रयोगः अद्यतनविषये कर्तुं न शक्यते, तद्वदेव लङ् लकारस्यापि प्रयोगः अद्यतनविषये कर्तुं न शक्यते। अनद्यतन भूतार्थवृत्तेः धातोः लङ् स्यात्। अतः स्पष्टतया अस्ति, अनद्यतने लङ् इति वर्तते, तर्हि अद्यतनं न भवेत् इति साक्षात् उक्तं। तर्हि अद्य भोजनम्, इदानीं भोजनम् अभवत् इति कथं वक्तुं शक्यते? भ्रमवशात्, कदाचित् अज्ञानवशात्, कदाचित् वेगवशात् वयं प्रयोगं कुर्मः, परन्तु दोषः। अग्रे लिङ् लकारः द्विविधः वर्तते, लङ् लिङ्। विद्यादौ लिङ्, आशिषि लिङ्। नाम विधि निमन्त्रणादिषु अर्थेषु लिङ् लकारः भवति, आशीर्वादार्थे लिङ् लकारः भवति। आशीर्वादार्थे यः लिङ् लकारो भवति तस्य प्रयोगः अपि भिन्नः। विद्यादिषु अर्थेषु यः लिङ् भवति तस्य रूपम् अथवा स्वरूपं भिन्नमस्ति। यथा भवेत्, भूयात्, पठेत्, पठ्यात् इति रूपभेदः। लिङ् लकारः समानः, परन्तु अर्थभेदात् रूपभेदः अपि भवति। अत एव वयं व्यवहारे लिङ् द्वयमस्ति, अतः दशलकाराः इति वदामः व्यवहारेपि। वेदे तावत् यदि लेट् लकारं स्वीकुर्मः तत्र लिङ् इति एकं स्वीकृत्य दशलकाराः इति वदामः। अतः अवान्तरभेदः अयं लिङ् लकारस्य। विद्यादौ लिङ्, आशिषि लिङ् इति रूपभेदम् आश्रित्य। विधि निमन्त्रणामन्त्रणाधीष्ट सम्प्रश्न प्रार्थनेषु लिङ् इति सूत्रम्। येषु अर्थेषु द्योत्येषु वाच्येषु वा लिङ् स्यात्। नाम एतेषु अर्थेषु लिङ् लकारो भवति, एतेषु अर्थेषु लोट् लकारोऽपि भवति। अतः लोट् लकारस्य लिङ् लकारस्य च अर्थः समानः। आज्ञार्थे लोट्, विध्यर्थे लिङ् इति वदामः। आज्ञा वा विधिर्वा अर्थः समानः, परन्तु रूपं भिन्नं, तदेव वैशिष्ट्यं। रूपं भिन्नम्, अर्थः समानः। आशिषि लिङ् इति आशीर्वादार्थे लिङ् लकारः भिन्नः अस्ति, तस्य रूपं भवति भूयात्। मङ्गलं भूयात्, शारदा शारदाम्भोज वदना वदनाम्बुजे सन्निधिं सन्निधिं क्रियात् इति तत्र आगच्छति श्लोके। सन्निधिं सन्निधिं क्रियात्, क्रियात् इति, कुर्यात् इति विद्यादिषु, क्रियात् इति
आशीर्वादे। अतः आशीर्वादः इत्युक्ते शुभाशंसनम्, आशंसनम् इति तात्पर्यम्। मङ्गलं भूयात् इत्यादयः प्रयोगाः तत्र भवन्ति। चैत्रः पठेत् इत्युक्ते छात्रः पठेत्, तत्र आदेशः, विधिः। एतस्य उदाहरणानि पूर्वं लोट् लकारे उक्तानि सन्ति, अतः पुनः अत्र न लिखितानि। केवलं लोट् लकारस्य स्थाने लिङ् लकारस्य प्रयोगः कर्तव्यः तावदेव। पठेत्, भवेत्, लिखेत्, हसेत्, गच्छेत्, लोट् लकारस्य लिङ् लकारस्य च अर्थः समानः, रूपभेदः अस्ति तावदेव। आशिषि लिङ् लोटौ इति सूत्रेण लिङ् लकारो विधीयते आशीर्वादार्थे। विद्यादिषु अर्थेषु विधिनिमन्त्रणामन्त्रण इत्यादिना सूत्रेण लिङ् लकारो विधीयते। आशीर्वादार्थे लिङ् अपि भवति, लोट् अपि भवति। यतोहि भवतात्, पठतात् इति रूपं भवति। तुह्योस्तातङ्गाशिष्यन्यतरस्याम् इति वर्तते। यत्र तातङ्गादेशः विकल्पेन भवति आशीर्वादार्थे। अन्येषामपि रूपाणि भवन्ति, न केवलं भवतात् पठतात् इति। तत्र आशीर्वादार्थे विशिष्य विकल्पेन प्रयोगः उक्तः तातङ् इति। अतः भवतु भवतात्, भवतां भवन्तु, भव भवतात् इति रूपद्वयम् उच्यते, तत्र विकल्पेन भवति इति कृत्वा। अतः आशीर्वादार्थे लिङ् अपि भवति, लोट् अपि भवति इति तात्पर्यम्। लोटः रूपं तु भिन्नं नास्ति, परन्तु लिङ्गः रूपं भिन्नमस्ति। भूयात्, क्रियात् इत्यादि रूपाणि भवन्ति। एवमेव लुङ्, भूतकाले लुङ् भवति। भूते लुङ् इति सूत्रेण भूतार्थवृत्तेः धातोः लुङ् स्यात्। भूतकाले विद्यमानात् धातोः लुङ् लकारो भवति। भूतकालः इत्युक्ते सामान्यभूतकालः, तत्र वैशिष्ट्यं नास्ति। लङ् लकारविषये तावत् वैशिष्ट्यमस्ति, अनद्यतनभूतकाले एव लङ् इति। अत्र तु अद्यतनं वा भवतु अनद्यतनं वा भवतु भूतकालः भवेत् तावदेव। नाम इदानीं भोजनम् अभूत्, ह्यः भोजनम् अभूत्, अद्य इदानीं कक्षा अभूत्, ह्यः कक्षा अभूत्। एवं रूपेण भूतसामान्ये लुङ् लकारस्य प्रयोगः क्रियते। यथा भविष्यत् सामान्ये लृट् लकारस्य प्रयोगः, तद्वत् भूतसामान्ये लुङ् लकारस्य प्रयोगः क्रियते। अतः तथापि वयं रूपं सुलभम् इति कृत्वा लङ् लकारस्य प्रयोगं कुर्मः। अभवत्, अपठत् एवं रूपेण, परन्तु तस्य प्रयोगवैशिष्ट्यमस्ति, तस्य प्रयोगः सामान्यमस्ति। एतस्य प्रयोगः सामान्यः, कदापि प्रयोक्तुं शक्यते। परन्तु लुङ् लकारस्य प्रयोगं वयं न्यूनं कुर्मः, परन्तु प्रयोगः करणीयः। कार्यम् अभूत्, इदानीं कार्यम् अभूत्, ह्यः कार्यम् अभूत्, गतवर्षे कार्यम् अभूत् इति भूतसामान्ये लुङ् लकारस्य प्रयोगः क्रियते। इदानीं लृङ्, स्वर्गकुमारमिश्रमहोदयेन हेतुहेतुमद्भावविषये पृष्टमासीत्। तत्र वैदिके आसीत् सः शब्दः लेट् इत्यत्र। इदानीं हेतुहेतुमद्भावे लृङ् लकारस्य प्रयोगः क्रियते। हेतुहेतुमद्भावादि लिङ् निमित्तं तत्र भविष्यत्यर्थे लृङ् स्यात् क्रियायाः अनिष्पत्तौ गम्यमानाय। लिङ् निमित्ते लृङ् क्रियातिपत्तौ इति सूत्रम्। लृङ् इति अन्तिमः लकारः, तस्य प्रयोगः कदा भवति इति चेत् कार्यकारणभावः यदा भवति तदा। भूते भाविनि लृङ् स्मृतः इति उक्तं, नाम भूतकालेपि भवति भविष्यत्कालेपि भवति। अत्र तावत् भविष्यत्यर्थे इति लिखितं, परन्तु भूते भावे लृङ् स्मृतः इति भूषणसारे अस्ति। लृङ् लकारस्य प्रयोगः भूतकालविषयेपि भवति भविष्यत्कालविषयेपि भवति। क्रियायाः अनिष्पत्तौ गम्यमानायां, क्रियायाः निष्पत्तिः नास्ति, फलस्य निष्पत्तिः नास्ति, तादृशसन्दर्भे लृङ् लकारस्य प्रयोगः कर्तव्यः। उदाहरणं, यदि भवान् आगमिष्यत् तर्हि कार्यम् अभविष्यत् इति एतादृशप्रयोगः। यदि तर्हि कार्यकारणभावः, एकं कार्यं भवति एकं कारणं भवति, अतः द्वयोरपि लृङ् लकारस्य प्रयोगः क्रियते। उदाहरणं, सुवृष्टिश्चेत् अभविष्यत् सुभिक्षम् अभविष्यत्। अगर बारिश होती अच्छी फसल भी होती,
अगर बारिश होगी अच्छी फसल भी होगी इति विश्वासः। एवं रूपेण भूतकालेपि भविष्यति कालेपि अस्य प्रयोगः क्रियते। लृङ् लकारस्य प्रयोगः तत्र कारणं कार्यम् इति विषयद्वयं। सुवृष्टिः इति कारणं, सुभिक्षम् इति कार्यं। कार्यकारणभावरूपः अर्थः वाक्ये भासते चेत् तदा लृङ् लकारस्य प्रयोगः उभयत्रापि भवति। नाम कार्यवाक्येपि भवति कारणवाक्येपि भवति। सुवृष्टिश्चेद् अभविष्यत्, यदि सुवृष्टिः अभविष्यत् इति कारणवाक्यं, तर्हि सुभिक्षम् अभविष्यत् इति कार्यवाक्यं। कार्यकारणयोः उभयोरपि वाक्ययोः लृङ् लकारः भवति। अतः एकत्र लृङ् अपरत्र लृङ् नास्ति इति नास्ति, यतोहि कार्यकारणभावः अस्ति चेदेव अयं लकारो भवति। अतः यदि भवान् आगमिष्यत् तर्हि सम्यक् अभविष्यत्। एवं रूपेण वयं सामान्यतया व्यवहारे प्रयोगं कुर्मः। आस् मध्ये अपि कुर्मः वा महोदय? भूतकाले अपि वयं कर्तुं शक्नुमः वा? हाँ, भूतकाले तत्र लङ् तत्र लङ् प्रयोगं कुर्मः वा? न लृङ् एव। अगर आप कार्यक्रम में आते तो बहुत अच्छा लगता, अच्छा होता इति वदामः खलु। यदि भवान् आगमिष्यत् कार्यक्रमे ह्यः तर्हि कार्यक्रमः इतोपि सम्यक् अभविष्यत् इति भूतकाले। अस्तु अस्तु महोदय, ह्यः अथवा वयं कालस्य एवम्। अतः भूतकाले अपि भवति, ह्यः वा परह्यः वा सामान्यतया। श्वः इति चेत् अगर आप आओगे तो अच्छा लगेगा, अच्छा कार्यक्रम होगा इति यदि वक्तव्यं तर्हि भविष्यत्कालः। यदि भवान् आगमिष्यति इति अर्थे, यदि भवान् आगमिष्यति तर्हि सम्यक् भविष्यति इत्यर्थे प्रयोगः। आगमिष्यत् इति वदामः चेत् भूतप्रयोगे भविष्यत्काले अपि भवति, भूतकाले अपि भवति। कार्यकारणभावः अस्ति खलु। अस्तु। कार्यकारणभावरूपः अर्थः भासेत तदा उभयोरपि लृङ् लकारो भवति। अवगतम्? ओके। एवं रूपेण दश लकाराः उक्ताः। लट् लिट् लुट् लृट् लेट् लोट् लङ् लिङ् लुङ् लृङ्। तत्र पञ्चमः लेट् लकारः वेदमात्रगोचरः। लिङ् इत्यत्र लिङ् द्विविधः, आशीर्लिङ् पुनः विधिलिङ् इति, विद्यादौ लिङ् इति। अतः आहत्य व्यवहारेपि वयं दशलकाराः इति वदामः। तत्र रूपाणि भिन्नानि भवन्ति, प्रत्येकं लकारेपि रूपाणि भिन्नानि भवन्ति। समानता क्वचिदस्ति, तत्र सार्वधातुकलकाराः आर्धातुकलकाराः इति भेदवशात् क्वचित् समानता वर्तते, क्वचित् रूपभेदः अपि वर्तते। इदानीं भवति अभवत्, भवति भवतु, भवति भवेत्, एतेषां समानता अस्ति किञ्चित्। भवति भवतु, भवति इति वर्तमानकाले, भवतु इति लोट् लकारे, लोट् आज्ञार्थे, अभवत् इति लङ् लकारे, भवेदिति विधिलिङ् लकारे। तत्र किञ्चित् भवे भव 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 इति सामान्यतया समानमस्ति। अतः भवति इति वयं जानीमश्चेत् लङ् लकारे कथं भवति इति यदि चिन्तनीयं तर्हि अभवत् तावदेव। भवति इत्यत्र ति इत्यस्य तु पुनः अडागमः योजनीयः। पठति अपठत्, तत्र समानता अस्ति किञ्चित्। एवं लोट् लकारेपि पठति पठतु तावदेव। एवमेव लिङ् लकारेपि पठति पठेत्। अतः चतुर्षु लकारेषु समानता भवति, अन्यत्र विषमता भवति, अन्यत्र भेदः भवति। पठति पपाठ, भवति बभूव लिट् लकारे रूपभेदः। अतः अन्येषु लकारेषु किञ्चित् काठिन्यं भवति, यतोहि तत्र नियमाः भिन्नाः सन्ति, रूपाणि विचित्राणि सन्ति। अतः अन्येषु लकारेषु सुलभतया अवगन्तुं न शक्यते, परन्तु लिट् लकारे लृङ् लकारे सुलभं। भविष्यति अभविष्यत्, पठिष्यति अपठिष्यत्। अतः लिट् लृङ् मैक्सिमम समानम्। अ तु इति भवति अभविष्यत्, भविष्यति
तदा कोऽपि वा धातुर्भवतु लृङ् लृट् एवं रूपेण समानं भवति। अन्यत्र रूपभेदः अवश्यं वर्तते इति दशलकाराणाम् इदानीं कश्चन परिचयः सम्पन्नः। इदानीं क्रियापदं प्रयोक्तव्यं चेत् न केवलं क्रिया पर्याप्ता, न केवलं धातुः पर्याप्तः, प्रत्ययाः आवश्यकाः। यथा नाम नामपदं तथा क्रिया क्रियापदं क्रियापदं भवेत् चेत् तत्र तिङ् प्रत्ययाः ति तस् अन्ति इति तीतः अन्तिः इति वयं व्यवहारे वदामः, तत्र तिङ् प्रत्ययाः आवश्यकाः। तिङ् इत्युक्ते यथा सुप् इत्यत्र सु औजस् सम् औषस् इति सुप् इति प्रत्याहारः 21 प्रत्ययाः तत्र सन्ति, तथैव अत्रापि तिङ् इत्यत्रापि प्रत्याहारः वर्तते। तिप् तस् झि इत्यारभ्य इड् वहि महिङ् इति आहत्य 18 प्रत्ययाः 18 तिङ् प्रत्ययाः सन्ति। तिप् तस् झि सिप् थस् थ एवं रूपेण 18 प्रत्ययाः। सुभिक्षम् इत्युक्ते सम्यक् इति, नाम कोऽपि क्लेशः नास्ति इति। इदानीं सुवृष्टिः भवति यत् किं भवति सुभिक्षं, सुभिक्षम् इत्युक्ते ट्रान्स्लेशन् किं वदामः, फसल् इति सामान्यरूपेण वदामः। प्रास्पेरिटी इति वक्तुं शक्नुमः। प्रास्पेरिटी एवं तदेव प्रास्पेरिटी इति वक्तुं शक्यते। विद्या विद्याशिशोश्च लिङ्लोटौ यत्र सुखेन भिक्षाम लभ्यते एवमेवं सत्यं सौख्यं तत् राज्यं सुभिक्षम् इति। सत्यं सौख्यं यत्र वर्तते अवश्यम्। तिङ् प्रत्ययेषु परस्मैपदप्रत्ययाः आत्मनेपदप्रत्ययाः इति विभागः अस्ति। परस्मैपदम् इति काचित् संज्ञा, आत्मनेपदम् इति काचित् संज्ञा। परस्मैपदम् इत्यस्य ति तस् झि सिप् थस् थ मिप् वस् मस् इति 9 प्रत्ययाः। तत्र एकवचनं द्विवचनं बहुवचनम् इति वर्तते एव। अत्र प्रथमपुरुषः मध्यमपुरुषः उत्तमपुरुषः इति पुरुषसंज्ञा उच्यते। तथा अनादिकालात् व्यवहारः अस्ति व्याकरणशास्त्रे। प्रथमपुरुषः मध्यमपुरुषः, प्रथमविभक्तिः इति अत्र न उच्यते, अथवा द्वितीयविभक्तिः इति वा अथवा मध्यमविभक्तिः इति वा न उच्यते। परन्तु तिङ् इत्यस्यापि विभक्तिसंज्ञा अस्ति, परन्तु विभक्तित्वम् अत्र न उच्यते, पुरुषत्वं प्रथमपुरुषः मध्यमपुरुषः उत्तमपुरुषः इति संज्ञा उच्यते। एवमेव आत्मनेपदविषयेपि त आतां झ थास् आथां ध्वम् इड् वहि महिङ् इति आत्मनेपदप्रत्ययाः भवन्ति। आहत्य 9 9 18 प्रत्ययाः क्रियापदविषये भवन्ति। अत एव भवति भवतः भवन्ति, तिप् अस्य भवति, तस् भवतः भवन्ति, भवसि भवथः भवथ, भवामि भवावः भवामः इति यद् रूपं दृश्यते व्यवहारे तस्य प्रक्रियायाम् एते प्रत्ययाः भवन्ति। भवति अत्र साक्षात् दृश्यते, भवतः अत्रापि किञ्चित्, भवन्ति अत्र झि इत्यस्य अन्ति इत्यस्य कः सम्बन्धः, तत्र झोन्तः इत्यादि प्रक्रियायां तत्र भवन्ति इति रूपं सिद्ध्यति। भवसि भवथः भवथ अत्रापि बहु वैशिष्ट्य नाम व्यत्यासः नास्ति। भवामि भवावः भवामः एवं रूपेण क्वचित् प्रत्ययेन सह क्रियापदस्य समानता अस्ति, क्वचित् साक्षात् विशिष्टमेव अस्ति, तत्र व्याकरणप्रक्रिया कारणम्। एवम् आत्मनेपदम् एधते एधेते एधन्ते एधसे एधेथे एधध्वे एधे एधावहे एधामहे एवं रूपेण आत्मनेपद रूपाणि। अतः क्रियापदम् एकं तु आत्मनेपदं भवति अथवा परस्मैपदं भवति अथवा उभयमपि उभयपदी इति वदामः।
इदानीं याचति याचते, करोति कुरुते, शक्यति शक्यते, पचति पचते, एवं रूपेण केचन धातवः उभयपदिनः सन्ति, केचन धातवः आत्मनेपदिनः एव अथवा परस्मैपदिनः। इदानीं पठति पठते इति न भवति, भवति भवते इति न भवति, तत्र सः परस्मैपदी एव आत्मनेपदी एव। एतत् कथं ज्ञातव्यं? कः धातुः आत्मनेपदप्रत्ययं प्राप्नोति, कः धातुः परस्मैपदप्रत्ययं प्राप्नोति इति चेत् तं विषयं पुनः अग्रिमकक्षायां वदिष्यामि। तत्र लघु नियमः अस्ति। तङ्गानावात्मनेपदं स्वरितञ्जितः कर्तृभिप्राये क्रियाफले अनुदात्तञ्जितात्मनेपदम्, एवं रूपेण तत्र नियमत्रयमस्ति। तद् जानीमश्चेत् एतत् ज्ञातुं शक्नुमः। परन्तु कः धातुः अनुदात्तेत्, कः धातुः स्वरितेत् इति ज्ञातुं धातुपाठः, सस्वरधातुपाठः लभ्यते पुस्तकं, सस्वरधातुपाठसहितं पुस्तकं लभ्यते। तत् पुस्तकं यदि पश्यन्ति तर्हि कः धातुः स्वरितेदस्ति, कः धातुः, इदानीं डुक्रिङ्करणे इति धातुः अस्ति। डुक्रिङ्करणे वस्तुतः कृ धातुः, परन्तु तत्र डु कृञ् इति अस्ति। तत्र कृञ् इति ञित् अस्ति, ञित् ञकारः इत्यस्ति इति कृत्वा उभयपदी, अतः करोति कुरुते इति भवति। पचति इति डुपचष्पाके इति, तत्र स्वरितेत् वर्तते, स्वरितेत् वर्तते इति कृत्वा स्वरितः स्वरः अस्ति, अतः उभयपदी पचति पचते उभयमपि भवति। इदानीं शेते इति अस्ति, शीङ् स्वप्ने, शीङ् इति ङित् अस्ति, अतः आत्मनेपदमेव भवति, शेते इत्येव भवति। शयति इति किमपि न भवति, शेति वा शयते शयति वा न भवति, शीङ् स्वप्ने। इदानीं भू धातुः अस्ति, भू, अत्र ङित्तपि नास्ति, ङित्तपि नास्ति, स्वरितेत् नास्ति, अनुदात्तेत् नास्ति, तर्हि शेषात् कर्तरि परस्मैपदम्, शेषः नाम अवशिष्टः यः अस्ति सः परस्मैपदी भवति इति। एवं रूपेण आत्मनेपदी धातुः कः, परस्मैपदी धातुः कः इति ज्ञातव्यं चेत् धातुपाठः अस्माभिः अवलोकनीयः, तदा अस्माभिः ज्ञायते। तदेव फसल इति उच्यते खलु, सुभिक्षम्। अकाल इति महोदय, आत्मनेपदी परस्मैपदी तत्र भेदः पुनः एकवारं महोदय, अहं न अवगच्छामि सम्यक्। भेदः अयमेव। इदानीम् आत्मनेपदी चेत् एते प्रत्ययाः भवन्ति, त आतां झ एते। न महोदय, प्रत्ययस्य रूल्स् भवान् उक्तवान् 3 रूल्स्। परस्मैपदी भवति चेत् पठति पठतः पठन्ति एवं रूपेण भवति। उभयपदी चेत् पठत् नाम याचति याचते इतिवत् रूपभेदः अस्ति। तत्र कारणं किम् इत्युक्ते मूलधातुः, धातुपाठे धातुः कथमस्ति। इदानीं वयं करोति इत्यत्र कः धातुः, कृ धातुः इति वदामः, सत्यं, परन्तु मूलपाठे कथमस्ति इत्युक्ते कृ इति नास्ति, डुक्रिङ्करणे इति वर्तते। डुक्रिङ्करणे इति धातुपाठे अस्ति, धातुः कः इति कृ धातुः, सत्यं, परन्तु मूलपाठः कः इति चेत् डुक्रिङ्करणे। डुक्रिञ् इत्यत्र ञकारः किमर्थं, डु इति किमर्थम् इति चेत् प्रयोजनम् अस्ति। कृञ् इति ञकारः अस्ति इति कृत्वा सः धातुः उभयपदी भवति। कथं, स्वरितञ्जितः कर्तृभिप्राये क्रियाफले इति एकं सूत्रं, तदग्रे पुनः वदिष्यामि इति कृत्वा मया इदानीम् अधिकं नोक्तं, तत् अग्रिमकक्षायां वदामि। अवश्यं वदिष्यामि, स्पष्टतां करोमि, तदा एव भवताम् इतोपि तत्र प्रयोगविषये स्पष्टता भवति। ञित् ञित् अस्ति, अतः उभयपदी नाम आत्मनेपदमपि भवति, उभयपदं नाम परस्मैपदमपि भवति इति तत् सूत्रं वदति। अतः या करोति इत्यपि भवति, कुरुते इत्यपि भवति, यतोहि तत्र ञित् धातौ ञकारः इत्यस्ति मूलपाठे। डु इत्यस्य द्वितः त्रिः इत्यादि प्रयोजनानि सन्ति। तत्र कृत्रिमम् इत्यादि शब्दः यदि निर्मातव्यः तर्हि डु इति आवश्यकं। डुपचष्पाके, पक्तिमम्, एतादृश पक्तिमम् इति एतादृश रूपाणि साधनीयानि सन्ति। अतः पाणिनिः किं करोति, तत्र अनुबन्धं निर्दिशति।
क्वचित् कृञ् इति, क्वचित् शीङ् इति ङकारं, क्वचित् ञकारं, क्वचित् षकार एवम् अन्यान्यं वर्णं निर्दिशति। तस्य प्रयोजनं भिन्नभिन्नम् अस्ति। अतः बहु सूक्ष्मेक्षिकया पाणिनिना अनुबन्धाः नाम इत्संज्ञकवर्णाः प्रत्ययेषु आदेशेषु धातुषु निर्दिष्टाः सन्ति। प्रत्येकम् अनुबन्धस्यापि भिन्नभिन्नं प्रयोजनमस्ति। तत्र मूलपाठं पश्यामश्चेत् सस्वरपाठः लभ्यते। तं पाठं यदि पश्यामः अस्माकं 100% निर्णयो भवति। सर डुपचस् प्राके हाँ अत्र ढु इत्यस्य का आवश्यकता अहं न जाने। तदेव पक्त्रिमम् इति रूपं साधनीयं। पक्त्रिमं द्वितः त्रिः इति सूत्रमस्ति। नाम डु इत् धातुः अस्ति चेत् तत्र त्रि प्रत्ययो भवति इति तत्र प्रयोजनम्। अत एव खलु कृत्रिमं पक्त्रिमम् इति रूपं सिद्ध्यति। अन्येषां धातूनां डु इति नास्ति, केषाञ्चन एव धातूनां डु इति अस्ति। डु इत्यस्य किं प्रयोजनं? द्वितः त्रिः इति सूत्रं प्रयोजनं। नाम त्रि प्रत्ययः भवति, त्रेर्मं नित्यम् इति, पुनः कृत्रिमम् इति भवति, पक्त्रिमम् इति भवति। क्रियया निर्वृत्तं, पाकेन निर्वृत्तं पक्त्रिमं, क्रियया निर्वृत्तं कृत्रिमं। कृत्रिमा कृत्रिमयोः कार्य कृत्रिमे कार्यसम्प्रत्ययः इत्यादि नियमाः सन्ति। तादृश शब्दाः निष्पादनीयाः सन्ति। अतः पाणिनिः धातुपाठे किं करोति? डु टु ट्वितोथुच टु टु इत् टु ओष्वि गतिवृद्ध्योः इति धातुः। अतः श्वयथुः इति भवति, यतोहि ट्वितोथुच इति सूत्रम्। टु इत् अस्ति चेत् तर्हि अथुच् प्रत्ययो भवति। टु इत् यस्य धातोः वर्तते तस्मात् धातोः अथुच् प्रत्ययो भवति श्वयथुः। एतादृश प्रयोगाः सन्ति खलु। ते कथं साध्यन्ते इत्युक्ते धातुपाठे सः टु डु एतादृश निर्देशं कृत्वा साधयति। एवं प्रयोजनम्। इतोपि प्रश्नाः सन्ति? आचार्य मम प्रश्नः अस्ति। अहम् अनेकवारं श्रुतवती यत् आत्मनेपदी क्रियापदानि किं for the self, for the sake of self, and परस्मैपदी क्रियापदानि for the sake of others। परन्तु भाषायां तत् न विद्यते। कथं जानीमि? भाषायामपि अस्ति, भाषायामपि युज्यते। कथम् इत्युक्ते इदानीं यस्य धातोः उभयपदत्वम् अस्ति, इदानीं तत्रैव युज्यते। केवलं धातुः आत्मनेपदमस्ति तत्र सः अर्थः न युज्यते, यतोहि तस्य स्वरूपं तथा अस्ति। यत्र परस्मैपदम्, इदानीं पठति इति अस्ति। पठति इत्युक्ते स्वस्य निमित्तं पठति, अन्यस्य निमित्तं वा पठति इति वक्तुं शक्यते सन्दर्भानुसारं। स्वस्य कृते प्रयोजनमस्ति पठति, परस्य कृते अन्यस्य निमित्तम् उत्तमं भवेत् अतः स्वयं पठति। एवमपि प्रयोजनं नाम स्वमुद्दिश्य प्रयोजनम् अथवा परम् उद्दिश्य प्रयोजनं तत् कुत्र भवति इत्युक्ते यत्र उभयपदित्वम् अस्ति तत्रैव, अन्यत्र तत् न स्वीकरणीयम्, अन्यत्र न युज्यते। उभयपदत्वं यत्र अस्ति तत्रैव। इदानीं करोति कुरुते, करोति इति चेत् कार्यं करोति परस्मै, कुरुते स्वस्य इति विशिष्य। परन्तु वयं व्यवहारे तथा अधिकतया अविचिन्त्य प्रयोगं कुर्मः। वस्तुतः भेदः अस्ति। स्वरितनितः कर्तृभिप्राये क्रियाफले आत्मनेपदं, परगामिनि क्रियाफले परस्मैपदम् इत्येव अस्ति नियमः। अधिकतया व्यवहारः आगतः एवं काले गच्छता कालेन तत्र मिश्रितप्रयोगान् वयं यथा इदानीम् अभवत् इति प्रयोगं कुर्मः तद्वत्। कार्यम् अभवत्, कार्यम् अभूत्, भूतकालः खलु, तर्हि भवतु प्रयोगं कुर्मः। परन्तु तथा नास्ति। विशिष्य यत्र स्वस्य कृतेपि प्रयोजनम् अपेक्षते
तत्र सः कुरुते इति विशिष्य प्रयोगं करोति। नागेशः कुरुते सुधीः इति स्वयं नागेशः स्वस्यापि प्रयोजनम् उद्दिश्य कुरुते इति प्रयोगं करोति काव्यादिषु अथवा ग्रन्थेषु। करोमि यद्यत् सकलं परस्मै परस्मै नारायणाय इति समर्पयामि। परन्तु तत्र अनेकानि क्रियापदानि किं भजति भजते तत्र कथं भजते आत्मनेपदी आत्मार्थं कथं करोमि। सत्यं भजे अहं भजे for myself तत्र बहुधा मिश्रितः प्रयोगाः दृश्यन्ते। नियमस्य आरम्भः एवमस्ति। नियमस्य प्रारूपं कर्तृगामिनि क्रियाफले आत्मनेपदं परगामिनि क्रियाफले परस्मैपदम् इति सूत्रविषयः। धन्यवादः। गुरुजी प्रणमामि। मम प्रश्नः यथा हि भवद्भिः उक्तं यत् सुभिक्षम् इत्यस्य अर्थः सुसस्यम् इति अपि मन्यितुं शक्यते। अवश्यम्। अहम् एकदा पञ्चतन्त्रे पठितवान् आसम्, सम्यक्तया तु न स्मरामि। पुनः दुर्भिक्षम् इति हिन्द्यां वदन्ति अकालः, अकाल सुभिक्षं कथं तर्हि फिर सुभिक्षं कथं तर्हि भवितुमर्हति एवं सत्यं सत्यं अकाल इत्युक्ते किम्? अकाल इत्युक्ते भोजनस्य अकालः एवं अकाल इत्युक्ते दुर्भिक्षं नाम तत्र असौविध्यम् असौख्यम् इत्येव अर्थः। असौख्य अकाल इत्युक्ते अकाल आ गया नाम जो अच्छा काल होना था आना था वो नहीं आया, वो नहीं हुआ, तो उसका मतलब क्या है? दुर्भिक्षम् इत्युक्ते असौख्यम् इत्येव अर्थः। नाम सुफलं नास्ति, निष्फलं दुष्फलम् इति वा। सम्यक्। गुरुजी इतोपि एकः संशयः। यथा हि वयं संस्कृतभारत्यां पाठयामः जनान् यद् एवम् अभवत्, ह्यस्तने दिवसेऽपि अभवत्, अद्यतनस्यापि अभवत्, तर्हि किं व्याकरणदृष्ट्या तद् सम्यक् वा असम्यक्? व्याकरणदृष्ट्या तत्र भेदः वक्तव्यः। अभूत् इति वक्तव्यं वा? अभूत् इति वक्तव्यं। तत्र वद धातोः अपि उक्तवान् इति प्रयोगं लिखन्ति। तत्र भावार्थं ते वदन्ति, परन्तु अयं विषये भेदः भवेत्। तदा एव यतोहि अनन्त्यतरे लङ् इति साक्षात् सूत्रमस्ति। अनन्त्यतरे लङ्। पुनरपि गुरुजी अहं मन्ये यद् यदि वयम् एतादृशं पाठयामः यद् अद्यतन कृते अभूत् इति प्रयोगं कर्तव्यः, ततः अद्यतनस्य पूर्वदिवसे यथा भूतकाले अभवत् एतस्य करोतु, तर्हि जनाः तु डिस्टर्ब् भविष्यन्ति। तदेव कष्टप्रयोगं त्यजन्ति। अभूत् इत्यत्र अभूत् अभूताम् अभूवन् इति भूधातोः, पठति इत्यत्र अपाठीत् इति, तत्र प्रयोगक्लेशः अस्ति भूतकाले। इत्युक्ते यदि वयं सभा अतः प्रयोगं कुर्वन्ति जनाः। न गुरुजी, इत्युक्ते यदि वयं सभायां प्रयोगः कुर्मः चेत् अद्यतनदिवसस्य अभूत् इति कुर्मः, परं यदि एतं लौकिके एव कुर्मः तर्हि सम्यक् चलति एवं चालयन्ति। एवं वा? एवं वा? नियमः नास्ति, परन्तु प्रयोगे आगतं, तथा व्यवहारे आगतं। यतोहि तत् कथमस्ति, महाराष्ट्रादिषु अपि तत्र प्रथमभूतकाल इति उच्यते। प्रथमभूतकाल इति वदन्ति। नाम पठति अपठत् भवति अभवत् इति प्रयोगसौकर्यमस्ति, प्रयोगसौविध्यम्। अतः तद्वशात् तं लकारं स्वीकुर्वन्ति सर्वत्र। तत् काले काले किं जातं तत्, तर्हि भूतकालः इत्युक्ते सामान्यभूतकालः जातः सः। यतोहि रूपक्लेशः नास्ति खलु, उच्चारणे अथवा अवगमने क्लेशः नास्ति। पठति अपठत् भवति अभवत्, तर्हि भूतकाले सः प्रयोगः बलात् स्वीकृतः नाम व्यवहारे, अनन्तरं सामान्यो जातः। तत्र भेदः एव न ज्ञायते इदानीं।
यदा वारं वारं तस्य प्रयोगं नाम वारं वारं दोषं कुर्मश्चेत् सः दोषाय न भवति, सः एव गुणः इति चिन्तयामः खलु। अहमपि अद्य प्रथमे एव अहं वारमेकमेव दृष्टवान् यत् अभूत् इति भविष्यति। धन्यवादाः। ओके, धन्यवादाः सर्वेभ्यः। पुनः अग्रिमकक्षायां मिलामः। अस्तु, धन्यवादः, नमो नमः। आचार्य, मम एकः प्रश्नः। पूर्वस्मिन् कक्षायां वयं विभक्तिः न आसाम् एकः प्रश्नः। तत्र क्रियापदानि किं भाषते वदति सन्ति, वयं द्वितीयविभक्त्यां वा उपयोगं कुर्मः अथवा चतुर्थी विभक्त्या? मम भ्रमः अस्ति। कृष्णः अर्जुनं वदति, कृष्णः अर्जुनं प्रति वदति। उभयथापि अस्ति प्रयोगः। कृष्णः अर्जुनं वदति, अर्जुनाय वदति। नाम तत्र अर्थः कीदृशः विवक्षितः इति विवक्षातः कारकाणि भवन्ति। भवत्याः अभिलषितं किं, भवती किम् इच्छति तदनुसारं चतुर्थी अपि भवति, द्वितीया अपि भवति, नाम सम्प्रदानमपि भवति, कर्म अपि भवति। अतः शुद्धप्रयोगः रघुवंशादिषु चतुर्थी प्रयोगः बहुधा दृश्यते। वसिष्ठः दिलीपाय उक्तवान् इति एतादृश अर्थे चतुर्थी प्रयोगः अस्ति। द्वितीयप्रयोगः तु अवश्यं भवति। दिलीपम् उक्तवान्, रामम् उक्तवान्, रामाय उक्तवान्। राम के लिए कहा, राम को कहा इति तावान् अर्थभेदः। कदाचित् निवेदनम् इति अर्थम् अवलोक्य चतुर्थी विभक्ति भवति वा? हाँ, निवेदनं भवति। उद्देशः इति अस्ति चेत् उद्दिश्य कथयति, उद्देशत्यागः अथवा उद्देशः, उसके लिए इति अर्थः यदि उसको तावदेव अर्थः विवक्षितश्चेत् द्वितीया, उसके लिए इति एतादृशः अर्थः विवक्षितश्चेत् चतुर्थी भवति। तावदेव। धन्यवादः। किञ्चित् अर्थभेदः, परन्तु तमेव वदति, तस्मैव वदति। उद्दिष्टं वस्तु अथवा उद्दिष्टः पदार्थः, उद्दिष्टः व्यक्तिविशेषः स एव। रामाय उक्तवान्, रामम् उक्तवान्, रामम् उद्दिश्य उक्तवान् इत्येव तात्पर्यम्। अतः उभयथापि चतुर्थी अपि शुद्धा, द्वितीया अपि शुद्धा। प्रसिद्धप्रयोगाः काव्यादिषु बहवः सन्ति, द्वितीयायाः चतुर्थ्याश्च। एवम्, ओके, समीचीनं, धन्यवादाः। धन्यवादः। धन्यवादः महोदय। धन्यवादः आचार्य। धन्यवादः।